श्रीगुरुभ्यो नमः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। एतावत्पर्यन्तम् अस्माभिः योगस्य लक्षणम् अनन्तरं संप्रज्ञातसमाधेः विषये च अधीतम्, असंप्रज्ञातसमाधेः विषये च अधीतम्। अधुना असंप्रज्ञातसमाधिं प्रति गन्तुं ये च योगिनः वर्तन्ते तेषां योगिनां तत् असंप्रज्ञातसमाधिः कथं शीघ्रं प्राप्यते, केषां प्राप्यते इत्यादि विषयकः विचारः अधुना क्रियते। तत्र योगिनः नवविधाः सन्ति। तत्र आदौ योगिनः त्रयः: मृदूपायः, मध्योपायः, अधिमात्रोपायः इति। मृदूपायः अपि त्रिविधः: मृदुसंवेगः, मध्यसंवेगः, तीव्रसंवेगः इति। एवं मध्योपायः अपि त्रिविधः, एवं अधिमात्रोपायः अपि त्रिविधः। आहत्य नवयोगिनः सम्पन्नाः। मृदूपाये त्रयः, मध्योपाये त्रयः, अधिमात्रोपाये त्रयः इति। एवं आहत्य नवयोगिनः भवन्ति। एतेषां नवयोगिनां चिरं, चिरतरं, क्षिप्रं, क्षिप्रतरम् इत्येवं रूपेण सिद्धयः भवन्ति उपायभेदेन। तत्र इतः परम् उपायाः कथ्यन्ते। आदौ तु क्षिप्रतरं सिद्धिः केषां भवति इत्ययं विषयः उपस्थाप्यते। तदर्थं सूत्रमारभ्यते तीव्रसंवेगानाम् आसन्नः इति। तीव्रसंवेगयोगिनः ये वर्तन्ते तेषाम् असंप्रज्ञातसमाधिः आसन्नतरः भवति इति सूत्रस्य अर्थः। तत्र ये च तीव्रसंवेगयोगिनः वर्तन्ते ते अधिमात्रोपायाः भवन्ति। ते च योगिनः अधिमात्रोपायाः भवन्ति। तेषाम् असंप्रज्ञातयोगः अथवा असंप्रज्ञातसमाधिः शीघ्रं प्राप्यते इत्यर्थः। तत्रापि विशेषः कश्चन वर्तते। तद्विशेषं बोधयितुम् अग्रिमं सूत्रम् आगच्छति: मृदुमध्यादिमात्रत्वात् ततोपि विशेषः इति। मृदुयोगिनः ये वर्तन्ते तेषाम् अपेक्षया मध्ययोगिनः आसन्नतराः भवन्ति समाधिं प्रति। एवमेव मध्ययोगिनः ये वर्तन्ते मध्ययोगिनः अपेक्षया अधिमात्रयोगिनः शीघ्रम् आसन्नतराः भवन्ति समाधिं प्रति। तस्मात् मृदुयोगिनः अपेक्षया मध्ययोगिनः विशेषाः, मध्ययोगिनः अपेक्षया अधिमात्रयोगिनः विशेषाः इति तदेव हि सूत्रस्य आशयः वर्तते। इतोप्येकदा सूत्रं पठामि: मृदुमध्यादिमात्रत्वात् ततोपि विशेषः। एवं कथम् असंप्रज्ञातसमाधिः अयं शीघ्रं प्रापयितुं शक्यते, शीघ्रं प्राप्तुं शक्यते इत्ययं विषयः एतावत्पर्यन्तम् उक्तः। इतोपि अयं समाधिलाभः यः वर्तते सः कथम् आसन्नतमः भवितुमर्हति इत्येतदर्थम् अन्यम् अपि मार्गं संसूचयितुम् अग्रिमं सूत्रं प्रणयति पतञ्जलिः: ईश्वरप्रणिधानाद्वा इति। अत्र वा इति यः शब्दः वर्तते तस्य शब्दस्य विकल्प सादृश्य अवधारण समुच्चय वितर्क प्रश्नाः अर्थाः भवितुमर्हन्ति। परन्तु वा इति प्रकृतः यः शब्दः अस्ति सूत्रे विद्यमानः तस्य तु शब्दस्य विकल्पः इत्येव अर्थः। तर्हि विकल्पः इत्ययमर्थः आगतश्चेत् अत्र अयमर्थः फलति, अयमपि अन्यः एकः मार्गः अस्ति इति। अर्थात् समाधिप्राप्तौ समाधिलाभे आसन्नतमत्वं प्राप्तुम् अयमपि एकः मार्गः अस्ति। कः सः मार्गः इति पृष्टे ईश्वरप्रणिधानम्। ईश्वरप्रणिधानं नाम किम्? प्रणिधानं नाम किम् इति चेत् प्रणिधानम् इति एकः भक्तिविशेषः अस्ति।
अयं भक्तिविशेषः समाधिलाभे आसन्नतमः भवति। अर्थात ईश्वरे कायिकरूपेण वाचिकरूपेण मानसरूपेण भक्तिविशेषं यदा वयं कुर्मः तदानीं समाधिलाभः आसन्नतमः भवति इत्ययमर्थः सूत्रात् प्राप्तः। ईश्वरे प्रणिधानं कर्तव्यम् इत्युक्ते स च ईश्वरः कीदृशः अस्ति, ईश्वरस्य वा स्वरूपं किम् अस्ति इत्यादि विचारान् वक्तुम् अग्रिमं सूत्रम् आगच्छति। क्लेशकर्म विपाकाशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः इति। अयम् ईश्वरः कीदृशः अस्ति इत्युक्ते क्लेशाः ये वर्तन्ते, कर्म विपाकाः ये वर्तन्ते, आशयाः च ये वर्तन्ते, तैः अपरामृष्टः वर्तते, तैः असंस्पृष्टः वर्तते, तैः असम्बद्धः अयं पुरुषविशेषः अयम् ईश्वरः वर्तते इति। तत्र क्लेशाः नाम के इत्युक्ते अविद्यादयः पञ्च एव क्लेशाः इति कथ्यन्ते। कर्म नाम धर्माधर्मौ, तयोः फलम् एव विपाकः इति उच्यते। कर्म विपाकः नाम कर्मणोः धर्माधर्मयोः कर्मणोः फलम् एव विपाकः। फलानुकूलाः ये संस्काराः ते एव आशयाः इति उच्यन्ते। एवम् अविद्यादयः ये पञ्चक्लेशाः धर्माधर्मयोः च फलं यद्वर्तते विपाकः, तेन च अनन्तरम् आशयाः च ये वर्तन्ते तैः च अयम् असंस्पृष्टः असम्बद्धः यः वर्तते पुरुषविशेषः सः एव ईश्वरः इति कथितम् अत्र सूत्रे। सांसारिकः यः वर्तते सः तु क्लेशादिभिः युक्तः भवति, अयं तु ईश्वरः क्लेशादिभिः रहितः भवति इति। तस्मादेव क्लेशादिभिः युक्तः अस्ति चेत् सः सांसारिकः, क्लेशादिभिः न युक्तः चेत् सः ईश्वरः इति एवं रूपेण व्यवस्था अत्र कृता। अत्र पुनः प्रश्नः, अत्र पुरुषविशेषः यः वर्तते ईश्वरः सः ज्ञानक्रियाशक्तिमान् भवेत् इत्युक्ते तस्यापि परिणामः भवेत्। प्रकृते तु अस्य पुरुषस्य परिणामः क्षम्यताम्, अयं तु पुरुषः अपरिणामी इति उच्यते। अपरिणामी इत्युक्त्वापि अस्य पुरुषस्य ज्ञानक्रियाशक्तिमत्वं च कथ्यते, तच्च कथम् इति पृष्टे तत्र ईश्वरस्य अनादिसिद्धं किञ्चित् शुद्धं सत्त्वात्मकं चित्तं वर्तते एव, यच्च निरतिशय ज्ञानशक्ति क्रियाशक्तिमत् चित्तमस्ति, तादृशं चित्तं तु ईश्वरस्यापि वर्तते। अतः न कोऽपि क्लेशः इति। अयं भगवान् किमर्थम् एतादृशं चित्तं वहति इत्युक्ते संसारः अयम् अर्णवरूपः समुद्ररूपः यः अयं संसारः, तादृशात् संसारात् जनानाम् उद्धरणेच्छया इदं चित्तम् उपादत्ते अयम् ईश्वरः। तादृश चित्तम् उपादत्ते इति कृत्वैव तत्र ज्ञानधर्मोपदेश भक्तानुग्रहः भवितुमर्हति, अन्यथा तु न भवितुमर्हति इति अयमाशयः एव श्रुतौ अपि कथितः ईश्वरस्य विषये स्वाभाविकी ज्ञानबलक्रिया च इति। एवं श्रुत्या ईश्वरस्य प्रमाणत्वं प्रदर्श्य स च यः वेदः सोऽपि वेदः ईश्वरेण एव प्रमाणीकृतः इत्ययमपि विषयः अत्र विशेषेण द्रष्टव्यः अस्ति। किञ्च ततः परं वेदप्रामाण्यात् यः सिद्धः ईश्वरः सर्वज्ञः, तस्य सर्वज्ञत्वे अपि अनुमानं कथ्यते। तत्र निरतिशयं सर्वज्ञत्वबीजम् इति सूत्रेण। अस्मदादीनां यत् ज्ञानं तत् ज्ञानं सातिशयं भवति, यच्च ईश्वरस्य ज्ञानं तत्तु निरतिशयं भवति। यच्च निरतिशयं ज्ञानं तदेव हि निरतिशयं ज्ञानं सर्वज्ञत्वबीजं भवति, सर्वज्ञत्वे कारणं भवति। तदेव हि सूत्रे कथितमस्ति
तत्र निरतिशयं सर्वज्ञत्वबीजम् इति। एवं ईश्वरस्य सर्वज्ञत्वम् अपि अत्र प्रदर्शितम्। अद्य एतावत् भवतु इति अहं चिन्तयामि। अग्रिमभागः यः वर्तते तं भागं वयम् अग्रिमव्याख्याने पश्यामः। धन्यवादाः।